मम प्रियाः देशवासिनः नमस्कारः। अद्य मन की बात कार्यक्रमे संवादं कुर्वतः मम मनसि महती पीडा अस्ति। एप्रिल मासस्य 22 दिनाङ्के पहलगांव इत्यत्र जातेन आतङ्क्याक्रमणेन देशस्य प्रत्येकं नागरिकः शोकाकुलः अस्ति। पीडितान् परिवारान् प्रति प्रत्येकस्मिन् भारतवासिनी महती सहानुभूति प्रवर्तते। भवतु नाम सः कस्यापि राज्यस्य निवासी, इतरभाषा भाषी वा, परं सः तेषां पीडाम् अवगच्छति ये तस्मिन् आक्रमणे परिजनान् पर्यत्यजन्। अहम् अनुभवामि यत् प्रत्येकं भारतीयस्य रक्तम् आतङ्क्याक्रमणस्य चित्राणि दृष्ट्वा क्वथितं जायमानमस्ति। पहलगाम इत्यत्र जातम् एतत् आक्रमणम् आतङ्किनां निराशां तेषां च कातरतां प्रदर्शयति। एतादृशे काले यदा काश्मीरे पुनः शान्तिमयं वातावरणं जायमानमासीत्, विद्यालयेषु महाविद्यालयेषु च स्फुरणमासीत्, निर्माणकार्याणि अभूतपूर्वगत्या जायमानानि आसन्, लोकतन्त्रं दृढं जायमानमासीत्, पर्यटकसङ्ख्यायाम् अतिवृद्धिः जायमाना आसीत्, अत्रत्यानां जनानाम् आयः वर्धमानः आसीत्, युवभ्यः नूतनावसराः परिकल्प्यमानाः आसन्। देशस्य शत्रवः, जम्मू काश्मीरस्य शत्रवः एतत् सर्वं नैव ऐच्छन्। आतङ्किनः, आतङ्कसाम्राजश्च इच्छन्ति यत् काश्मीरक्षेत्रं पुनः ध्वस्तं स्यात्, अतः ते तादृशं कुचक्रं रचितवन्तः। आतङ्कवादं विरुध्य प्रवर्तमाने एतस्मिन् युद्धे देशस्य एकता, 40,100,कोटिमितानां भारतीयानाम् ऐक्यम् अस्माकं प्रमुखा शक्तिरस्ति। एषः एव ऐक्यभावः आतङ्कवादं विरुध्य अस्माकं निर्णायकद्वन्द्वस्य आधाररूपोऽस्ति। देशस्य समक्षं विद्यमानस्य समाह्वानस्य प्रतीकारार्थम् अस्माभिः स्वीयसङ्कल्पाः दृढीकरणीयाः। राष्ट्ररूपेण अस्माभिः स्वीया दृढेच्छाशक्ति प्रदर्शनीया भवेत्। अद्यत्वे विश्वम् अवलोकयति यत् एतस्य आतङ्क्याक्रमणस्य अनन्तरं समग्र देशः एकस्वरेण उद्घोषं कुरुते। सखायः, अस्मासु भारतवासिषु यः आक्रोशः प्रवर्तते, सः आक्रोशः विश्वस्मिन् अस्ति। आतङ्क्याक्रमणस्य अनन्तरं विश्वस्य विविधभागेभ्यः सहानुभूतिः आप्यमाना वर्तते। वैश्विकनेतारः मामपि दूरभाषं कृतवन्तः, पत्राणि लिखितवन्तः, सन्देशान् च प्रेषितवन्तः। जघन्यरीत्या कृतस्य आतङ्क्याक्रमणस्य सर्वे कठोरनिन्दां कृतवन्तः। मृतकानां परिवारजनेभ्यः सहानुभूतिं च प्रकटितवन्तः। समग्रं विश्वम् आतङ्कवादं विरुध्य प्रवर्तमाने अस्माकं युद्धे 40,100,कोटि भारतीये सह वर्तते। अहं पीडितपरिवारान् प्रति पुनः आश्वासनं करोमि, ते निश्चप्रचं न्यायं प्राप्स्यन्ति। एतस्य आक्रमणस्य दोषिणः षड्यन्त्रकर्तारश्च कठोरतमम् उत्तरं प्राप्स्यन्ति। सखायः, दिनद्वयपूर्वं देशस्य महान्तं वैज्ञानिकं डॉक्टर के कस्तूरिरङ्गनवर्यं वयम् अन्तिमप्रणामं कृतवन्तः। यदा कदा चाहं कस्तूरिरङ्गनवर्यं मिलितवान्, प्रायः भारतस्य युवप्रतिभाविषये, आधुनिकशिक्षाविषये, अन्तरिक्षविज्ञानविषयेषु चासौ चर्चां करोति स्म। विज्ञानशिक्षा भारतीय अन्तरिक्षकार्यक्रमान् नवशिखराणि यावत् नेतुं तदीयं योगदानं सर्वदैव स्मरिष्यते। तस्य नेतृत्वे इसरो सङ्घटनं नूतनम् अभिज्ञानं प्राप्नोत्। तदीये मार्गदर्शने ये अन्तरिक्षकार्यक्रमाः अग्रे गताः, तैः भारतप्रयासाः विश्वस्मिन् मान्यतां प्राप्नुवन्। अधुना भारतं येषाम् उपग्रहाणाम् उपयोगं करोति, तेषु बहवः उपग्रहाः डॉक्टर कस्तूरिरङ्गनवर्यस्य निर्देशने एव प्रक्षिप्ताः आसन्। तस्य व्यक्तित्वे एकः इतोपि विशिष्टः विषयः आसीत्। तं च विषयं युवानः अवश्यं शिक्षितुम् आचरितुं वा शक्नुवन्ति। सः सदैव नवाचारार्थं प्रमुखतां कल्पितवान्। किमपि नूतनं शिक्षितुं, ज्ञातुं, नवीनं च आचरितुं तदीया दृष्टिः अत्यन्तं प्रेरिका अस्ति। डॉक्टर के कस्तूरिरङ्गनवर्यः देशस्य नूतनायाः राष्ट्रियशिक्षानीतेः सज्जीकरणे अत्यन्तं महत्त्वाधायिनीं भूमिकां निभालितवान्।
डॉक्टर कस्तूरिरङ्गनवर्यः एकविंशतितमशताब्दस्य आधुनिकावश्यकतानाम् अनुसारं भाविप्रोन्नतशिक्षायाः विचारम् उपस्थापितवान्। देशस्य निस्वार्थसेवायां राष्ट्रनिर्माणे च तदीयं योगदानं सर्वदा स्मरिष्यते। अहं डॉक्टर के कस्तूरिरङ्गनवर्यं प्रति विनम्रभावेन श्रद्धाञ्जलिम् अर्पयामि। मम प्रियाः देशवासिनः, एतस्मिन्नेव एप्रिल् मासे आर्यभट्ट इत्यस्य उपग्रहस्य प्रक्षेपणस्य 50 वर्षाणि अभवन्। अद्य यदा वयं 50 वर्षाणाम् एतां यात्रां स्मरामः, तदा अनुभूतिः भवति यत् अस्माभिः कीदृशी प्रगतिः कृता। अन्तरिक्षे भारतस्य स्वप्नानाम् एतड्डयनम् एकस्मिन् काले केवलम् उत्साहेन समारब्धम्। राष्ट्रार्थं किञ्चित् करणीयम् इति स्वप्नं मनसि निधाय केचन युववैज्ञानिकाः, येषां पार्श्वे न वर्तमानकालिकानि आधुनिकसंसाधनानि आसन्, नैव च विश्वस्य प्रविधिं यावत् प्राप्ते सामर्थ्यं यदि किमपि आसीत् तर्हि सा आसीत् प्रतिभा, परिश्रमः, देशाय किञ्चित् करणीयमिति उत्साहः। ऋषभशकटेषु द्विचक्रिकासु च अस्माकीनानां वैज्ञानिकानां विशिष्टोपकरणानां नयनानयनपराणि चित्राणि भवद्भिः दृष्टानि स्युः। तस्य समर्पणस्य राष्ट्रसेवायाः भावनायाश्च परिणामः अस्ति यत् अद्य एतत् सर्वं परिवर्तनं सञ्जातम्। भारतम् अद्य ग्लोबल स्पेस पावर इति विश्वान्तरिक्षशक्तिसम्पन्नम् अभवत्। वयं 4,100 उपग्रहाणां युगपत् प्रक्षेपणं कृत्वा नूतनं कीर्तिमानं रचितवन्तः। भारतं विश्वस्य प्रथमं राष्ट्रम् अस्ति यत् चन्द्रस्य दक्षिणध्रुवे सम्प्राप्तवत्। भारतेन मार्स ऑर्बिटर मिशन इत्येतत् अभियानम् अपि आरब्धम्। अथ आदित्य L1 मिशन इत्येतेन अभियानेन वयं सूर्यस्य समीपं प्राप्तवन्तः। साम्प्रतं भारतं सकले विश्वे सर्वाधिकमूल्यनिष्पादकानां परं सफलान्तरिक्षाभियानानां नेतृत्वं कुर्वत् अस्ति। विश्वस्य बहवः देशाः सोपग्रहाणाम् अन्तरिक्षाभियानानां च कृते भारतीय अन्तरिक्षानुसन्धानसङ्घटनस्य सहायतां स्वीकुर्वन्ति। मित्राणि, यदा वयं भारतीयान्तरिक्षानुसन्धानसङ्घटनेन विहितस्य कस्यापि उपग्रहस्य प्रक्षेपणं पश्यामः, तदा वयं गौरवस्य अनुभूतिं कुर्मः। एतादृशीम् एव अनुभूतिम् अहं तदा कृतवान् यदा अहं 14,200 वर्षे PSLV-C-23 इत्यस्य प्रक्षेपणस्य साक्षी अभवम्। 19,200 वर्षे द्वितीयचन्द्रयानस्य अवतरणावधौ अपि अहं बेङ्गलूरुनगरस्थिते इसरो सङ्घटनकेन्द्रे उपस्थितः आसम्। तदा चन्द्रयानम् अपेक्षितां सफलतां नैव प्राप्तवत्। वैज्ञानिकानां कृते तत्क्षणम् अति कठिनमासीत्, परमहं स्वनेत्राभ्यां वैज्ञानिकानां धैर्यं साहसं च पश्यन् आसम्। कतिपयवर्षाणाम् अनन्तरं सकलं विश्वं दृष्टवत् यत् कथं ते एव वैज्ञानिकाः तृतीयचन्द्रयानाभियानं सफलम् अकुर्वन्। मित्राणि, साम्प्रतं भारतेन अन्तरिक्षसम्बद्धं स्वीयं क्षेत्रं नैजसमवायेभ्यः अपि उद्घाटितम्। अद्यत्वे बहवः युवानः अन्तरिक्षसम्बद्धेषु नवोद्यमप्रकल्पेषु उपलब्धिः प्राप्नुवन्ति। 10 वर्षेभ्यः पूर्वम् अस्मिन् क्षेत्रे केवलम् एकः एव समवायः कार्यरतः आसीत्, परं साम्प्रतं देशे सपाद-300 अपि अधिकाः अन्तरिक्षक्षेत्रीया नवोद्यमसमवायाः कार्यरताः वर्तन्ते। आगामिनि काले अन्तरिक्षक्षेत्रे अनेकाः सम्भावनाः सन्ति। भारतं नूतनोन्नतिं प्राप्स्यति। देशः गगनयान, स्पेडेक्स, चन्द्रयान 4 सदृशानां महत्त्वपूर्णाभियानानां कृते सज्जोऽस्ति। वयं वीनस ऑर्बिटर मिशन, मार्स लैंडर मिशन इत्येतयोः शुक्रमङ्गलग्रहसम्बद्धयोः अभियानयोः कार्यं कुर्वन्तः स्मः। अस्माकम् अन्तरिक्षवैज्ञानिकानां नवाचारैः देशवासिनः नूनं गौरवान्विताः भविष्यन्ति। सखायः, विगतमासे म्यांमारदेशे आगतस्य भूकम्पस्य भयावह चित्राणि अस्माभिः सर्वैरपि अवश्यं दृष्टानि स्युः। भूकम्पेन तत्र महती हानिः जाता। भग्नभवनानाम् अवशेषेषु ये जनाः अवबद्धाः, तेषां कृते प्रत्येकं क्षणं प्रतिश्वासं महत्त्वपूर्णमासीत्।
अतः भारतेन म्यांमारदेशस्य अस्माकं भ्रातृभगिनीभ्यः ऑपरेशन ब्रह्मा इत्येतत् आपत्साहाय्याभियानम् आरब्धम्। वायुसेनायाः विमानानि, नौसेनायाः पोताः च म्यांमारदेशस्य सहायतायै भारतात् प्रेषिताः। तत्र भारतीयदलेन अस्थायी चिकित्सालयस्य अपि निर्माणं कृतम्। भवनेषु या हानिः जाता तस्या आकलने अभियन्त्रीणां दलेन सहायता कृता। भारतीयदलेन तत्र कम्बलानि, शिविरसामग्र्यः, औषधानि, खाद्यपदार्थानि, अन्यवस्तूनि च वितरितानि। सहायताभियानार्थं भारतीयदलं तत्रत्यैः जनैः च सुबहु प्रशंसितम्। सखायः संकटेऽस्मिन् साहसधैर्यबुद्धिमत्तानां च अनेकानि उदाहरणानि समक्षम् आगतानि। भारतीयापत्सहायतादलेन 70-वर्षीया एका वृद्धा रक्षिता, या भावनावशेषे 18 होराभ्यः बद्धा आसीत्। ये जनाः साम्प्रतं दूरदर्शने मन की बात कार्यक्रमं पश्यन्तः सन्ति ते तस्याः महिलायाः मुखं द्रष्टुं शक्नुवन्ति। भारतात् गतेन आपत्सहायतादलेन तस्याः प्राणवायुस्तरस्थिरीकरणात् आरभ्य भग्नानाम् अस्थिनाम् उपचारः कृतः, अथ अन्यसहायता अपि प्रदत्ताः। यदा एषा महिला चिकित्सालयात् बहिरागता तदा अस्माकम् आपत्सहायतादलं प्रति तया आभारः प्रकटितः। एतया उक्तं, भारतीयापत्सहायतादलस्य कारणेन एव सा नवजीवनं प्राप्तवती। बहवः जनाः अस्माकं दलं सूचितवन्तः यत् दलस्य कारणेन एव ते तेषां परिवारजनान्, मित्राणि च पुनः मिलितवन्तः। सखायः भूकम्पस्य अनन्तरं म्यांमारदेशस्य माण्डले स्थिते एकस्मिन् बौद्धविहारे अपि केचन जनाः बद्धाः इति आशंका आसीत्। अस्माकम् आपत्सहायतादलेन तत्रापि सहायताभियानं प्रचालितं, तस्मात् सुरक्षाकर्मिणः बौद्धभिक्षूणाम् आशीर्वादान् प्राप्तवन्तः। ऑपरेशन ब्रह्मा इत्येतस्मिन् आपत्सहायताभियाने ये जनाः सहभागं कृतवन्तः, वयं तेषां कृते गौरवानुभूतिं कुर्मः। अस्माकं काचित् परम्परा अस्ति, संस्काराः च सन्ति। तदनु वसुधैव कुटुम्बकम् इत्येषा भावना अस्मासु अस्ति, अर्थात् सकलं विश्वं परिवारत्वेन वयम् अङ्गीकुर्मः। संकटस्य समये विश्वमित्ररूपेण भारतस्य तत्परता अथ मानवतायाः कृते भारतस्य प्रतिबद्धता अस्माकम् अभिज्ञानं जायमानमस्ति। मित्राणि, अफ्रीका महाद्वीपवर्तिनि इथोपिया देशे प्रवासी भारतीयानाम् एकम् अभिनवप्रयासम् अहं ज्ञातवान्। इथोपिया देशे निवसन्तः भारतीयाः एतादृशान् बालान् उपचारार्थं भारतं प्रेषयन्ति ये जन्मतः एव हृदयरोगग्रस्ताः भवन्ति। एतादृशेभ्यः बालेभ्यः भारतीयपरिवारैः सहायता अपि प्रदीयते। यदि कस्यापि बालस्य परिवारः धनाभावात् भारतम् आगन्तुम् असमर्थः अस्ति चेत् तस्यापि प्रबन्धनम् अस्माकं भारतीयभगिनीभ्रातरः कुर्वन्तः सन्ति। प्रयासः एषः अस्ति यत् गभीररोगेभ्यः ग्रस्तः इथोपिया देशस्य प्रत्येकं बालः उपचारं प्राप्नुयात्। प्रवासी भारतीयानाम् एतत् श्रेष्ठ कार्यम् इथोपिया देशे प्रशंसितम्। भवन्तः जानन्ति यत् भारते चिकित्सा सुविधाः सततं वर्धमानाः वर्तन्ते। एतासां च लाभम् अन्यदेशानां नागरिकाः अपि प्राप्नुवन्ति। सखायः केवलं कतिपयदिनपूर्वं भारतेन अफगानिस्तान जनानां कृते प्रभूतमात्रायां सूच्यौषधमपि प्रेषितमस्ति। एतत् सूच्यौषधं रेबीज, टिटनेस, हेपेटाइटिस बी, इन्फ्लुएंजादि मारकरोगाणां निवारणार्थं प्रयुक्तं भविष्यति। अस्मिन्नेव सप्ताहे भारतेन नेपालस्य निवेदनमाधृत्य औषधानां, सूच्यौषधानां च प्रभूतमात्रा तत्र प्रेषिता अस्ति। एतैः सूच्यौषधैः थैलेसीमिया, सिकल सेलेति रोगपीडितानाम् उत्कृष्टोपचारं सुनिश्चितं भविष्यति। यदापि मानवतायाः सेवा अपेक्षिता भवति, भारतं सदैव अग्रे याति। अनागते चापि एतादृशासु सर्वासु आवश्यकतासु सर्वदैव भारतम् अग्रगामी भविष्यति। सखायः सद्य एव वयम् आपदा प्रबन्धनविषये चर्चां कृतवन्तः। कस्याश्चिदपि च प्राकृतिकापदायाः निवारणे यन्मुख्यतमे भवतः तद्भवताम् अवधानं जागृतिश्च स्तः। अस्याम् अतन्द्रायां भवन्तः चलदूरभाषस्य एकेन विशेषेण ऐप् इति सौविध्यतन्त्रेण साहाय्यं लब्धुं शक्नुवन्ति।
सौविध्यतन्त्रमिदं भवन्तं कस्मादपि प्राकृतिकविप्लवात् त्रातुं समर्थमस्ति। एतस्य चाभिधानमपि सचेत इति ख्यापितमस्ति। सचेततन्त्रं भारतस्य राष्ट्रीय आपदा प्रबन्धन प्राधिकरणेन विकासितमस्ति। जलप्रलयः स्यात्, चक्रवातः वा, भूस्खलनं, जलोद्वेलनं, वन्याग्निः, हिमस्खलनं, प्रवातः, चण्डवातः, विद्युत्प्रहारः वा अस्तु, सचेततन्त्रं भवन्तं सर्वथा संसूचितं संरक्षितं च कर्तुं प्रयतते। अनेन तन्त्रेण भवन्तः वायुगुणसम्बद्धाः अद्यतनसूचनाः अपि प्राप्तुं शक्नुवन्ति। अस्य वैशिष्ट्यं क्षेत्रीयासु भाषास्वपि सूचनाप्रदानमस्ति। भवन्तः अप्यस्य तन्त्रस्य उपयोगं कुर्वन्तु, स्वीयानुभवान् च अस्माभिः संविभाजयन्तु। मम प्रियाः देशवासिनः, वयमद्य अखिलविश्वे भारतस्य प्रतिभानां प्रशंसां शृणुमः। भारतस्य युवजनैः भारतमालक्ष्य वैश्विकं मन्तव्यं परिवर्तितमस्ति। कस्यचिदपि देशस्य यूनां रुचिः कुत्रास्ति, कस्यां दिशायां वा अस्ति, तेन ज्ञायते यत् तस्य देशस्य भविष्यत् कीदृशं भविष्यति इति। अद्य भारतस्य युवजनाः विज्ञानं, प्रविधिं, नवाचारं च प्रति अग्रे सरन्ति। एतादृशानि क्षेत्राणि येषाम् अभिज्ञानं पूर्वं दुरवस्थासदृशैः कारणैः भवति स्म, तत्रापि युवभिः एतादृशानि उदाहरणानि प्रस्तुतानि सन्ति यानि अस्मासु नूतनोत्साहं सञ्चारयन्ति। छत्तीसगढ़े दन्तेवाड़ा स्थितं विज्ञानकेन्द्रम् अद्यत्वे सर्वेषां ध्यानम् आकर्षयति। किञ्चित् कालपूर्वं यावत् दन्तेवाड़ा क्षेत्रस्य नाम केवलं हिंसाचरणस्य, अशान्तेश्च कारणेन कुख्यातम् अवर्तत, परमद्य तत्रत्यं विज्ञानकेन्द्रं बालानां तेषां च पित्रोः कृते नूतनम् आशांशुम् उद्भावयति। विज्ञानकेन्द्रेऽस्मिन् आगमनं बालेभ्यः अतीव रोचते। ते अधुना नूतनयन्त्राणां सर्जनं कुर्वन्ति, प्रविधिनां योगेन नवोत्पादान् च उपकल्पयन्ति। तैः 3D प्रिंटर इति त्र्यायामी मुद्रकाणां, यान्त्रिककारयानानाम्, अन्येषां च नवप्रवर्तनानां विषये ज्ञानस्य अवसरः प्राप्तः। किञ्चित् कालपूर्वमहं गुजरात साइंस सिटी इत्यत्र विज्ञानदीर्घानाम् उद्घाटनं कृतवान्। एतादृशीभिः वीथिकाभिः आभासः भवति यद् आधुनिकविज्ञानस्य क्षमता कीदृशी अस्ति। विज्ञानम् अस्माकं कृते कियत् कर्तुमर्हति। मया सूचना वाप्तास्ति यदासां दीर्घानां कृते तत्रत्येषु बालकेषु बहूत्साहः वर्तते। विज्ञानं, नवोन्मेषं च प्रति वर्धमानम् एतदाकर्षणं भारतम् अवश्यमेव नूतनोत्कर्षं प्रदास्यति। मम प्रियाः देशवासिनः, अस्माकं देशस्य बृहत्तमं बलम् अस्माकं 40,000,000,000 नागरिकाः, तेषां सामर्थ्यं, इच्छाशक्तिश्च स्तः। यदा च कोटिशः जनाः सम्भूय केनचिद् अभियानेन संयुज्यन्ते तदा तस्य प्रभावः प्रबलः भवति। अस्य एकम् उदाहरणं मातृनाम्ना वृक्षमेकम् इत्यभियानं वर्तते। अभियानमिदं तस्याः मातुः कृते अस्ति यया वयं जनिताः स्मः, सहैव च तस्याः पृथिव्याः मातुः कृतेऽप्यस्ति या अस्मान् अङ्के धारयति। सखायः जूनमासस्य 5 दिवसे विश्व पर्यावरण दिने अस्याभियानस्य 1 वर्षं सम्पन्नं भवति। अभियाने अस्मिन् वर्षावधौ अशेषदेशे मातुः नाम्ना 40,000,000,000 वृक्षाः रोपिताः। भारतस्य एतदुपक्रमं दृष्ट्वा देशात् बहिरपि जनैः स्वीयमातृनाम्ना वृक्षाः रोपिताः सन्ति। भवन्तः अप्यस्य अभियानस्य सहभागिनो भवन्तु, येन वर्षान्ते भवन्तोऽपि स्वीयसहभागितायाः गर्वम् अनुभवन्तु। सखायः वृक्षाः शैत्यं प्रयच्छन्ति, वृक्षाणां छायया उष्णतायाः विमोचनं भवति, एतत्तु वयं सर्वे जानीमः। परं गतदिनेषु मया एतत् सम्बद्धम् अन्यमेकं वृत्तं ज्ञातं येन ममावधानम् आकृष्टम्। गुजरातस्य अहमदाबाद नगरे विगतवर्षेषु 70,00,000 वृक्षाः रोपिताः सन्ति। एतैः वृक्षैः अहमदाबादस्य हरितक्षेत्रं बहुवर्धितं वर्तते। अनेन सहैव साबरमती नद्याः तटविकासेन, कांकरिया सदृशानां सरोवराणां पुनर्निर्माणेन चात्र जलनिकायानां संख्या वर्धिता अस्ति।
साम्प्रतं वार्तापत्रिकाणां विवरणानाम् अनुसारेण विगतवर्षेषु अहमदाबादनगरं वैश्विकतापवृद्धिं विरुध्य संघर्षकर्तृषु नगरेषु अन्यतमं सञ्जातम्। इदं परिवर्तनं वातावरणे च प्रसृतं शैत्यं तत्रत्याः जनाः अपि अनुभवन्ति। अहमदाबादे रोपिताः वृक्षाः तत्र नवसमृद्धेः कारणभूताः जायन्ते। अहं पुनः भवतः सर्वान् अध्यर्थयामि यत् पृथिवीं स्वस्थां कर्तुं पर्यावरण परिवर्तनस्य आह्वानं सम्मुखीकर्तुं आत्मनः बालानां च भविष्यं रक्षितुं मातुः नाम्ना एकं वृक्षम् अवश्यं रोपयन्तु। सखायः प्राचीना लोकोक्तिः वर्तते यत्र अभिलाषस्तत्र मार्गः इति। यदा वयं किमपि नूतनं कर्तुं निश्चयं कुर्मः तर्हि लक्ष्यमपि अवश्यं साधयामः। भवद्भिः पार्वत्यक्षेत्रेषु उत्पादितानि आताफलानि तु अवश्यं खादितानि स्युः। परं यद्यहं पृच्छामि यत् अपि भवद्भिः कर्णाटके उत्पादितं सेव इति आताफलं सेवितं वा, तर्हि भवन्तः आश्चर्यान्विताः भविष्यन्ति। सामान्यतया वयं चिन्तयामः यत् सेव इति आताफलानि केवलं पार्वत्यक्षेत्रेषु एव विकसन्ति। परं कर्णाटकस्य बागलकोट वास्तव्येन शैलतेली वर्येण समतलेषु अपि भूभागेषु आताफलं रोपितमस्ति। तस्य कुलाली ग्रामे 35 मितेऽपि अधिके तापांशे आताफलवृक्षाः फलप्रदाः जाताः। वस्तुतः शैलतेली महोदयाय कृषिकार्यं रोचते स्म। यदा अनेन आताफलोत्पादने प्रयासः विहितः तदा सः साफल्यम् अधिगतवान्। अद्य तेन रोपितेषु आताफलवृक्षेषु बहुसंख्यायां फलानि भवन्ति येषां विक्रयेण असौ प्रभूतं धनमपि अर्जयति। सखायः यदेव सेव इति आताफलानां चर्चा भवति तर्हि किन्नौरक्षेत्रीयाणाम् आताफलानां विषये अवश्यं श्रुतं स्यात्। आताफलानां कृते विख्याते किन्नौरे केसरस्य उत्पादनम् आरब्धमस्ति। सामान्यतया हिमाचले केसरस्य उत्पादनम् अल्पं भवति स्म, परमधुना किन्नौरस्य रमणीयायां सांगला उपत्यकायाम् अपि केसरस्य उत्पादनम् आरब्धमस्ति। ईदृशमेव अन्यं दृष्टान्तं केरलस्य वायनाड जनपदस्य अस्ति। अत्रापि केसरस्य उत्पादने साफल्यम् अवाप्तम्। वायनाडे च केसरोत्पादनं कस्मिंश्चित् भूक्षेत्रे अथवा मृत्तिकायां नैव अपितु एरोपोनिक्स प्रविधेः उपयोगेन विधीयमानमस्ति। ईदृशः एव विस्मयास्पद प्रयोगः लीचिकानाम् उत्पादनेन साकं विहितोऽस्ति। अस्माभिः श्रूयते स्म यत् लीचिकाः बिहारे, पश्चिमबङ्गाले, झारखण्डे वा उत्पाद्यन्ते। परमधुना दक्षिणभारते राजस्थाने चापि लीचिकोत्पादनं भवति। तमिलनाडोः थिरुविरा अरासुवर्यः कॉफीपेयस्य कृषिं करोति स्म। कोडाईकनाल क्षेत्रे असौ लीचिका वृक्षाणि रोपितवान्। तस्य 7 वर्षाणां परिश्रमेण अधुना तेषु वृक्षेषु फलानि उद्भवन्ति। लीचिकोत्पादने तस्य साफल्येन अन्येपि समीपवर्तिनः कृषकाः समुत्प्रेरिताः जाताः। राजस्थाने जितेन्द्र सिंह राणावतः लीचिकोत्पादने साफल्यम् अधिगतवान्। सर्वाण्यपि एतानि उदाहरणानि अतीव प्रेरणास्पदानि वर्तन्ते। यदि वयं किमपि नूतनं कर्तुं सङ्कल्पयामः, कष्टानि सन्त्यपि दृढतया कार्यं साधयामः तर्हि असम्भवमपि सम्भवं कर्तुं शक्यते। मम प्रियाः देशवासिनः, अद्य एप्रिल मासस्य अन्तिमः रविवासरः वर्तते। कतिपयेष्वेव दिवसेषु मई मासः आरभते। भवतः अहम् अद्यतः प्रायः 8,100 वर्षपूर्वकालं नेष्यामि। 17,19 वर्षे एप्रिल मई मासयोः देशे अद्वितीयं स्वातन्त्र्ययुद्धं प्रचलति स्म। आङ्ग्लीयाः प्रबलं शोषणं कुर्वन्ति स्म। निर्धनानां, वञ्चितानां, कृषकाणां च शोषणम् अमानवीयं स्तरमपि अतिक्रान्तमासीत्। बिहारस्य उर्वरभूमौ एते आङ्ग्लीयाः कृषकान् नीलपत्राणाम् उत्पादनार्थं विवशीकुर्वन्ति स्म। नीलकृष्या कृषकाणां क्षेत्राणि वन्ध्यानि जायन्ते स्म। परमाङ्ग्लीयाः विषयेऽस्मिन् नितरां पराङ्मुखाः आसन्। एतादृशायां स्थितौ 17,19 वर्षे गान्धीवर्यः बिहारस्य चम्पारणं प्राप्तवान्। कृषकाः गान्धीवर्यं न्यवेदयन् यदस्माकं भूमिः म्रियमाणा अस्ति, भोजनार्थम् अन्नं नास्ति। लक्षशो कृषकाणां तया पीडया गान्धिनः मनसि सङ्कल्पः समुद्भूतः।
ततश्चैव ऐतिहासिकः चम्पारण सत्याग्रहः आरब्धः। चम्पारण सत्याग्रहः भारते गान्धिनः प्रथमः महान् प्रयोगः आसीत्। गान्धिनः सत्याग्रहेण निखिलम् आङ्ग्लशासनम् अस्थिरं जातम्। आङ्ग्लशासनेन कृषकाणां कृते नीलोत्पादनस्य अनिवार्यनियमः स्थगितीकृतः। एतादृशेन विजयेन स्वातन्त्र्यसङ्घर्षे नूतनोत्साहः प्रसृतः। भवन्तः जानन्तः स्युः यदस्मिन् सङ्घर्षे बिहारस्य अन्यस्यापि पुत्रस्य प्रभूतं योगदानमासीत्, यो हि स्वातन्त्र्यप्राप्तेः अनन्तरं देशस्य प्रथमः राष्ट्रपतिः अभवत्। असौ महाविभूति डॉक्टर राजेन्द्र प्रसादः आसीत्। तेन चम्पारण सत्याग्रहविषयकं पुस्तकमपि लिखितं। चम्पारणे सत्याग्रहः इत्याख्यं पुस्तकं प्रत्येकं युवजनेन नूनं पठनीयं वर्तते। भ्रातरः भगिन्यश्च एप्रिल मासेनैव स्वातन्त्र्यसङ्घर्षस्य अनेके अविस्मरणीयाः अध्यायाः सम्बद्धाः वर्तन्ते। एप्रिल मासस्य एव 6 दिने दाण्डीयात्रा सम्पादिता आसीत्। मार्च मासस्य 12 दिवसादारभ्य 24 दिनेभ्यः सञ्चालिता एषा यात्रा आङ्ग्लियान् स्तब्धान् कृतवती। एप्रिल मासे एव जलियावालाबाग् नरसंहारः दुरापादितः। पंजाब भूमौ अस्य रक्तसिक्तस्य इतिहासस्य साक्ष्याणि अद्यापि विद्यन्ते। सखायः कतिपयदिवसानन्तरं मई मासस्य 10 दिनाङ्के प्रथमस्य स्वातन्त्र्यसङ्घर्षस्य वर्षपूर्तिः अपि आगम्यमाना वर्तते। स्वतन्त्रतायाः प्रथमसङ्घर्षे यत् स्फुल्लिङ्गः उद्भूतः, सः एव अग्रे लक्षशो योद्धॄणां कृते महान् करदीपः संवृत्तः। सद्यः एव एप्रिलस्य 26 दिने अस्माभिः 47-उत्तर-1800 स्वातन्त्र्यसङ्घर्षस्य शीर्षनायकस्य बाबू वीर कुंवर सिंहस्य पुण्यतिथिः मानिता अस्ति। बिहारस्य एषः महासैनिकः अखिलदेशम् उत्प्रेरयति। एतादृशानामेव लक्षशः स्वातन्त्र्यवीराणां नित्यस्मृतयः अस्माभिः सजीवाः करणीयाः। तेभ्यः वयं याम् ऊर्जां प्राप्नुमः सा अस्माकम् अमृतकालीयान् सङ्कल्पान् सुदृढीकरोति। सखायः मन की बात प्रसारणस्य सुदीर्घायाम् अस्यां यात्रायां भवद्भिः अनेन कार्यक्रमेण साकम् आत्मीयः सम्बन्धः स्थापितः अस्ति। देशवासिनः याः उपलब्धिः अन्येभ्यः संविभाजयितुम् इच्छन्ति ताः मन की बात माध्यमेन सर्वेभ्यः प्रसारयन्ति। आगामिनि मासे वयं पुनः मिलित्वा देशस्य वैविध्यानां गौरवास्पद परम्पराणां नूतनोपलब्धीनां च विषये चर्चां करिष्यामः। वयं तेषां जनानां विषये ज्ञास्यामः ये स्वीयसमर्पणेन सेवाभावनया च समाजे परिवर्तनम् आपादयन्ति। यथा पूर्वं भवन्तः स्वीयान् विचारान् उपक्षेपणांश्च प्रेषयन्तः स्युः। धन्यवादः। नमस्कारः।